शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु शन्नः गुरुत्रयाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः नक्षत्रं पुष्पमेव च योगस्य गणं चैव सर्वं विष्णुमयं जगत् ॐ विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञाः प्रवर्तमानः गुणगणविशेषणविशिष्टाय लीलायां शुभपुण्यर्थं गोत्रनामः स्वर्गगोत्रनामधेयः बोधेगा मम आत्मनः श्रुति स्मृति पुराणोक्त वेदोक्त शास्त्रोक्त गणपति नमो देवी महादेव्ये शिवाय शरणं नमः नमः प्रतिवक्त्राय नियताप्रकाशवता ध्याये ध्यानं सर्वे माते श्रीगंगा देवी नमो नमः एतानि पाठ्यमर्घ्यमुद्रादिते नमो नमः नानापर्वणप्रतिदिवाञ्जाया हेतिपरिवारपाणः हस्तमो विस्वापयोनानि विद्वान् पुमान् पुमाभूषं परिपातं स्वतः सिन्धुर्गप्रार्थनेषु मनाशो गुणविशेषणविशिष्टाय वेलायां शिवपुण्यतिथौ अध्यक्षिणा Vamos